अतिथिसत्कारः। श्रीपुरनामके ग्रामे सदानन्दः नाम कश्चित् भाग्यवान् आसीत्। सः अत्यन्तं गौरवेण आदरेण च अतिथिसत्कारं करोति स्म। आत्मना क्रियमाणः अतिथिसत्कारः एव अतीव श्रेष्ठः इति सः भावितवान् आसीत्। सदानन्दस्य गृहं ये अतिथयः आगच्छन्ति स्म ते सर्वे तं श्लाघन्ते स्म। एतस्मात् सदानन्दः महान्तं सन्तोषम् अनुभवति स्म। परन्तु कदाचित् गोपालनामकः कश्चित् सदानन्दस्य गृहे अतिथिसत्कारं स्वीकृत्य श्रीरङ्गे स्थितेन रङ्गनाथेन क्रियमाणस्य अतिथिसत्कारस्य अनन्तरं भवतः अतिथिसत्कारः एव श्रेष्ठः इति उक्तवान्। स्वस्य अपेक्षया रङ्गनाथः श्रेष्ठः इत्यंशं ज्ञात्वा सदानन्दः गोपालं पृष्टवान्। सः रङ्गनाथः कः, तस्य वैशिष्ट्यं किम् इति। तदा गोपालः महता आश्चर्येण, भवान् रङ्गनाथस्य विषयं न जानाति वा? अतिथिसत्कारविषये तस्मात् ज्ञातव्यं बहु अस्ति। तस्य विशेषता वचनैः वक्तुं न शक्यते। कदाचित् भवान् श्रीरङ्गं गत्वा तं पश्यतु, तदा भवता एव ज्ञायते सर्वमपि इति सदानन्दम् उक्तवान्। एतत् श्रुत्वा सदानन्दः अनन्तरदिने एव श्रीरङ्गं प्रति प्रस्थितवान्। रङ्गनाथस्य गृहं प्राप्तवान् च। रङ्गनाथस्य गृहं तु लघु आसीत्। सः गृहस्य पुरतः एव उपविष्टवान् आसीत्। स्वगृहम् आगतवन्तं सदानन्दं दृष्ट्वा तस्य परिचयादिकं पृष्टवान्। सदानन्दः स्वस्य वास्तविकपरिचयम् अनुक्त्वा वज्रवाणिज्यनिमित्तम् आगतवान् अस्मि इति रङ्गनाथम् उक्तवान्। भवान् वज्राणि विक्रेतुम् इच्छति चेत् साम्बमूर्तेः गृहं गच्छतु। सः वज्राणि दृष्ट्वा योग्यमूल्यस्य कथने निपुणः अस्ति इति उक्तवान् रङ्गनाथः। अनुक्षणम् एव सदानन्दः, अहं भवतः अतिथिः भवितुं शक्नोमि वा इति पृष्टवान्। स्वामिन्, भवान् धनिकः इव दृश्यते। अहं तु निर्धनः अस्मि। भवतः यथोचितं सत्कारं कर्तुं मया न शक्येत इति उक्तवान् रङ्गनाथः। अहं भवतः गृहे एव वासं कर्तुम् इच्छामि। भवतः कष्टं भवति चेत् साम्बमूर्तेः गृहं गमिष्यामि इति उक्तवान् सदानन्दः। सदानन्दस्य वचनं श्रुत्वा रङ्गनाथः, अतिथिसत्कारम् अवकाशः प्राप्तः चेत् तत् परमसौभाग्यकरं भावयामि। भवता अन्यत्र गमनं चिन्तनीयं नास्ति इति उक्त्वा गौरवेण तं गृहस्य अन्तः नीत्वा पादप्रक्षालनार्थं जलं दत्तवान्। किञ्चित् समयानन्तरं रङ्गनाथस्य पत्नी भोजनं सज्जीकृतवती। भोजने अधिकभक्ष्याणि न आसन्, किन्तु भोजनं रुचिकरम् आसीत्। भोजनानन्तरं सदानन्दः, अहं साम्बमूर्तेः गृहं गमिष्यामि इति उक्तवान्। परन्तु रङ्गनाथः एतत् अनङ्गीकृत्य, भवान् अस्माकं गृहे एव अतिथिसत्कारं स्वीकृत्य गच्छेत् इति उक्तवान्। कथम् अत्र मया समययापनं करणीयं? न विनोदसाधनानि न वा भोजनसाधनानि अत्र। रङ्गनाथस्य अतिथिसत्कारः सरलः अस्ति। मम गृहे तु अतिथीनां कृते विभिन्नभक्ष्याणि क्रियन्ते। तथापि गोपालः रङ्गनाथस्य सत्कारः एव श्रेष्ठः इति कथम् उक्तवान् इति सदानन्दः चिन्तितवान्। तावती काले रङ्गनाथस्य पत्नी, पुत्राः, अनुजः च तत्र आगतवन्तः। ते सर्वे श्रीपुरस्य विशेषतां वदतु इति सदानन्दं प्रार्थितवन्तः।
सः यदा विषयं वदति स्म तदा ते सर्वे अवधानेन विषयं श्रुतवन्तः। सम्भाषणसमये सदानन्दः गीतं गायति इति ज्ञात्वा गीतम् अपि गापितवन्तः ते। एतावत्पर्यन्तं सदानन्दस्य वचनं श्रद्धया कोऽपि न श्रुतवान् आसीत्। एतस्य गीतम् अपि कोऽपि न श्लाघितवान् आसीत्। इदानीम् आत्मना गीतं यत् गीतम् अस्ति तत् श्रुत्वा सर्वे श्लाघितवन्तः इति कारणतः सदानन्दः नितरां सन्तुष्टः। अतिथिसत्कारः नाम न केवलं पूर्णोदनभोजनदानम् अपितु अतिथीनां वचनस्य श्रवणम् अपि। तेषु स्थितस्य कलानैपुण्यस्य प्रदर्शनार्थम् अवकाशः कल्पनीयः च इति मनसि एव चिन्तितवान् सदानन्दः। अनन्तरं सदानन्दः एतस्य श्रीरङ्गस्य वैशिष्ट्यं किम् इति रङ्गनाथं पृष्टवान्। तदा रङ्गनाथः, प्रतिदिनं वयं यं ग्रामं पश्यामः तत्र वैशिष्ट्यं किमपि न भासते। अस्माकं ग्रामे पुरातनाः देवालयाः, फलवाटिकाः च सन्ति। अत्यन्तं प्राचीनम् एकं दुर्गम् अपि अस्ति। भवान् एतत् दुर्गं द्रष्टुम् इच्छति चेत् मम पुत्राः भवते दर्शयिष्यन्ति, परन्तु तत् दूरे अस्ति। गमनागमने भवतः श्रान्तिः भवेत् इति उक्तवान्। वस्तुतः ग्रामदर्शने सदानन्दस्य इच्छा न आसीत्। अतः सः इदानीम् एव अहं श्रान्तः अस्मि इति वदन् रङ्गनाथस्य गृहसदस्यानां कलानैपुण्यविषये पृष्टवान्। रङ्गनाथः चित्रकलायां, तस्य पत्नी गानकलायां, तस्य अनुजः कवितालेखने, तदीयाः पुत्राः च मृत्तिकया विविधपाञ्चालिकानिर्माणे च निपुणाः आसन्। सदानन्दः सर्वेषाम् अपि निपुणतां द्रष्टुम् इष्टवान्, परन्तु रङ्गनाथः अनङ्गीकृत्य भवतः प्रयाणस्य श्रान्तता एव न अपगता। अन्यच्च अद्य महान् घर्मः अस्ति अपि, अतः भवान् विश्रान्तिं स्वीकरोतु इति उक्तवान्। परन्तु सदानन्दः महान्तम् अनुरोधं कृतवान्। तदा रङ्गनाथः, वयं सर्वे भवन्तं बहु इष्टवन्तः। कानिचन दिनानि भवान् अत्र तिष्ठेत् इति अस्माकम् अपेक्षा अस्ति। श्वः आरभ्य भवान् अस्मासु एकैकस्यापि कलानैपुण्यं द्रष्टुम् अर्हति। अतः भवान् अत्रैव तिष्ठतु इति उक्तवान्। एतत् श्रुतवतः सदानन्दस्य सन्तोषः जातः। वस्तुतः सर्वं द्रष्टुं तस्मिन् सहना न आसीत्। तथापि अतिथिना सह गृहस्थस्य व्यवहारः कथं भवेत् इति सः ज्ञातवान्। इतः परं गृहम् आगतवतां पुरतः स्वविषये अधिकं किमपि न वक्तव्यम् इति सः चिन्तितवान्। न केवलम् एतावत्, आगताः कदा गच्छन्ति इति न चिन्तनीयम्। प्रत्युत ते अधिकदिनानि तिष्ठन्तु इत्येव मनसि भावना भवेत् इत्यपि ज्ञातवान् सः। मध्याह्ने सदानन्दस्य अभिरुचिं ज्ञातवती आसीत् इति कारणतः रङ्गनाथस्य पत्नी रात्रौ भोजनार्थं सदानन्दस्य इष्टं पाकम् एव कृतवती आसीत्। भोजनानन्तरं सर्वे किञ्चित् कालं सम्भाषणं कृतवन्तः। अनन्तरं रङ्गनाथः सदानन्दं प्रकोष्ठं नीत्वा, भवान् स्वस्य अपेक्षां वदतु इति उक्तवान्। अत्यन्तं सामान्यः एषः रङ्गनाथः धनिकस्य मम अपेक्षां कथं पूरयेत्? भवतु एषः सम्यक् पाठनीयः इति चिन्तयन् सदानन्दः, यदि मम अपेक्षा भवता पूरयितुं न शक्यते तर्हि अहं चिन्तयामि यत् भवता पूरयितुम् अशक्याम् अपेक्षाम् अहं पृष्टवान् इति। भवान् चिन्तयति यत् भवता मम अपेक्षा न पूरिता इति। एवम् उभयोः अपि असन्तोषः
अतः यः कोऽपि भवतु स्वसामर्थ्यं विचिन्त्य वाग्दानं करोति चेत् वरं खलु इति उक्तवान्। भवतः वचनम् अक्षरशः सत्यं, किन्तु भवतः अपेक्षां पूरयितुं मम शक्तिः अस्ति एव। अतः एव अहं भवन्तं तथा पृष्टवान्। भवान् संकोचं विना स्वस्य अपेक्षां वदतु इति उक्तवान् रङ्गनाथः। तदा सदानन्दः असहनया उक्तवान्, देवलोकं गत्वा अप्सरसां नृत्यं द्रष्टव्यम् इति मम अपेक्षा इति। रङ्गनाथः तस्मै मञ्चं दर्शयन्, इदानीं भवान् विश्रान्तिं स्वीकरोतु, भवतः अपेक्षा निश्चयेन पूरिता भविष्यति इति उक्त्वा ततः गतवान्। मञ्चे शयनस्य अनुक्षणम् एव सदानन्देन निद्रा प्राप्ता। निद्रायां तेन स्वप्नः दृष्टः। स्वप्ने सः देवलोकं गतवान्, तत्र अप्सरसां नृत्यं दृष्टवान्। अनन्तरदिने यदा सः निद्रतः उत्थितवान्, तदा तस्य महती तृप्तिः जाता आसीत्। सः गत्वा रङ्गनाथं कृतज्ञताम् उक्त्वा, अहं कथं तं स्वप्नं दृष्टवान् इति पृष्टवान्। सः स्वप्नः न, वास्तविकता इति उक्तवान् रङ्गनाथः। अनन्तरं समग्रं वास्तविकविषयं सदानन्दम् उक्तवान् च। एकदा मम गृहं कश्चित् अतिथिः आगतः आसीत्। सः मया कृतेन अतिथिसत्कारेण अत्यन्तं तृप्तः सन्, महानुभाव, अहं कश्चित् तपस्वी, मयि स्थितयाः शक्तेः अल्पभागः वा सज्जनाय दातव्यः इति मम इच्छा अस्ति। इदानीं सा इच्छा फलिता अस्ति। अद्य आरभ्य प्रतिदिनं भवतः असाध्या अपेक्षा अपि पूर्यते। अतः भवान् अपारसम्पत्तेः स्वामी सन् एवम् एव अतिथिसत्कारं कुर्वन् सुखेन जीवतु इति अनुग्रहं कृतवान्। तदा अहं किञ्चिदपि सन्तोषम् अननुभवन्, स्वामिन्, मम अदृष्टेन एव भवादृशः तपस्वी मम गृहम् अतिथिरूपेण आगतः अस्ति। भवतः वरः अपायकरः इति मम भाति, यतः अपेक्षा मनसः सम्बन्धा अस्ति। मनसः नियन्त्रणं महते क्लेशाय। अतः एतस्य वरस्य दुरुपयोगः कदाचित् भवेत्। एतस्मात् बहूनां कष्टम् अपि भवेत्। एतादृशः वरः इन्द्रियनिग्रहिणां भवादृशानाम् एव भवतु। मादृशस्य सामान्यस्य उचितं न भवति इति उक्तवान्। भवतु, प्रतिदिनं भवतः गृहे 100 सुवर्णनाणकानि पतन्तु इति वरं ददामि वा इति पृष्टवान् अतिथिः। स्वामिन्, मानवाः स्वशक्त्या एव सर्वं सम्पादयेयुः। तथा सम्पादनेन धनेन एव सुखम् अनुभवेयुः च। मया सम्पादितेन धनेन एव अहम् अतिथिसत्कारं करोमि। अतः भवदीयं वरम् अहं न इच्छामि इति उक्तवान् अहम्। भवतु, अतिथयः यत् धनम् आभरणं च पृच्छन्ति तत् यथा भवान् दद्यात् तथा वरं ददामि वा इति पुनः पृष्टवान् अतिथिः। तदा अहं, स्वामिन्, तदपि मया सम्पादितं धनं न भवति खलु, अतः अतिथीनां मनस्सन्तोषार्थं धनकनकवाहनानाम् आवश्यकता न भवेत् वा इति पृष्टवान् अतिथिः। तथा चेत् मम गृहं न केवलम् अतिथयः अपि तु याचकाः अपि आगच्छन्ति। अहं दाता भवितुं न इच्छामि। दूरप्रदेशेभ्यः ये आगच्छन्ति तेभ्यः आश्रयं दत्त्वा तेषां सत्कारः करणीयः इत्येव मम इच्छा। मानवस्य अपेक्षा मनसः सम्बन्धा भवति। यदि मनसः तृप्तिः भवेत् तर्हि मानवस्य अपेक्षा एव न भवेत्। मनसः तृप्त्यर्थं मह्यं शक्तिं ददातु इति प्रार्थितवान् अहम्। तावता अतिथिः वास्तविकविषयं ज्ञात्वा
स्वयं एव भवतः गृहं यः अतिथिः आगच्छति तस्मै आतिथ्यं ददातु भवान्। भवतः अतिथीनाम् अपेक्षा रात्रौ निद्रासमये पूर्यते, तेषां तृप्तिः भवति इति वरं दत्त्वा ततः गतवान्। तस्मात् दिनात् तेन क्रमेण एव अहम् अतिथिसत्कारं कुर्वन् अस्मि इति। एतत् विवरणं श्रुतवतः सदानन्दस्य संशयाः परिहृताः अभवन्। रङ्गनाथः स्वार्थं विना निस्वार्थभावनया अतिथीनां मानसिकतृप्त्यर्थं प्रयत्नं करोति। अतः एव मत्तः आतिथ्यं स्वीकृतवान् गोपालः रङ्गनाथं श्लाघमानः एकवारं गच्छतु तस्य गृहम् इति उक्तवान् इति चिन्तितवान् सः। अनन्तरं सदानन्दः स्वग्रामं गत्वा स्वव्यवहारे परिवर्तनं कृतवान्। कोऽपि अतिथिः आगत्य तं श्लाघते चेत् मया दीयमानात् आतिथ्यात् अपि श्रीरङ्गस्य रङ्गनाथस्य आतिथ्यम् एव श्रेष्ठम् इति विनयेन वदति स्म सः। कथा समाप्ता।